लोकवीर्यं महापूज्यं सर्वरक्षाकरं विभुं पार्वतीहृदयानन्दं शास्तारं प्रणमाम्यहम्। विप्रपूज्यं विश्ववन्द्यं विष्णुशम्भो प्रियं सुतं क्षिप्रप्रसादनिरतं शास्तारं प्रणमाम्यहम्। मत्तमादङ्गदमनं कारुण्यामृतपूरितं सर्वविघ्नहरं देवं शास्तारं प्रणमाम्यहम्। अस्मत्कुलेश्वरं देवम् अस्मच्छत्रुविनाशनम् अस्मदिष्टप्रदातारं शास्तारं प्रणमाम्यहम्। पाण्ड्येश्ववंशतिलकं केरळे गिरिविग्रहम् आर्तत्राणपरं देवं शास्तारं प्रणमाम्यहम्। पञ्चरत्नात्यमेदत्यो नित्यं शुद्धः पठेत् नरः तस्य प्रसन्नो भगवान् शास्ता वसति मानसे। यस्य धन्वन्तरी माता पिता देवो विषन्नमः तं शास्तारमहं वन्दे महावैद्यं दयानिधिम्। भूतनाथ सदानन्दा सर्वभूतदयापरा रक्ष रक्ष महाबाहो शास्त्रे तुभ्यं नमो नमः। अखिलभुवनदीपं भक्तचित्ताब्जसूरं सुरगणपरिसेव्यं तत्त्वमस्यादिलक्ष्यं हरिहरसुदमीशं तारकब्रह्मरूपं शबरिगिरिनिवासं भावये भूतनादम्। स्वामिये शरणमय्यप्पा स्वामिये शरणमय्यप्पा स्वामिये शरणमय्यप्पा।